लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परां वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं वन्दे श्रीरामानुजास्तकं रामानुजाय मुनये नमः मुक्तिमात्रं कामातुरोऽपि कुमतिः कलयन्नभीष्टम् यामामनन्तु यमिनां भगवद्ध्यानानां तामेव विन्दति गतिं तमसः परस्तात् सुरसेकरदुष्करेण कामातिगोपितपसा क्षपयन्नघानि रामानुजाय मुने ननु इत्युक्ता को वा मही सहचरे कुरुते अनुरागं रामानुजाय नम इत्य गृणीते यो मान मत्परमधस्मरदूषितोऽपि प्रेमातुरप्रियतमामपहाय पद्मां भूमा भुजंग शयनन्तमनुप्रयाति वामालकानाय वाघोरिकागृहीतं क्षेमाय किंचिदपि कर्तमहीमहममानं रामानुजोऽयम् इति पतिर्यदनेवेक्षमां मामाय कोऽयमिति मुञ्जति माधवोऽपि रामानुजेति अधीतं विदितं जगत्यां नामीपनश्रुतिसमीपपैति येषां मामामदीय इति सद्बुद्धे प्रेषितास्ते कामान् विद्यमनसो निपत्यन्तो योद्धोदः नामानुकीर्त्यनरकातिहरं यदेयं योमादिरोहिति पदं सकलोऽपि लोकः रामानुजोऽयं यतिपतिर्यदि नाविरासीत् को मादृशः प्रभाता भवमुक्तरीतम् सीमामहेन्द्रपरिधं पृथिवामेवावाप्तुं वैमानकेश्वरपुरीमामधिवासितुं वा व्योमादिरूढमपि न सृहयन्ति नित्यं रामानुजाङ्घ्रियुगलं शरणं प्रपन्ना मामाधुनं धुनोति मनसोऽपि न गोचरयत् भूमानकेन पुरुषेण सहानुभूय प्रेमानविन्दहृदयप्रियभक्तलब्जे रामानुजाङ्घ्रिकमले रमतां मनो मे श्लोकास्तकमिदं पुण्यं यो भक्तप्लज्जहं पठेत् आकारत्रयसम्पन्नः सुखाब्धितरति धृतं स्वस्ति जय श्रीराम।